హాయ్ అండి, ఈరోజు మేము కాకినాడకి బయలుదేరాము. అక్కడ పరిపూర్ణానంద స్వామి గారి ఆశ్రమంలో శ్రీపీఠం దగ్గర మేము రేపు లలిత సౌందర్యలహరి సుందరాకాండ పారాయణము గురు పౌర్ణిమ సందర్భంగా చేయిస్తున్నాము. శరీరం సురూపం తథా వా కళత్రం యశశ్చారు చిత్రం ధనం మేరుతుల్యం గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 కళత్రం ధనం పౌత్రాది సర్వం గృహం బాంధవా సర్వమేతద్ధి జాతం గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 షడంగాదివేదో ముఖే శాస్త్ర విద్య కవిత్వాదిగద్యం సుపద్యం కరోతి గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 విదేశేషు మాన్యః స్వదేశేషు ధన్యః సదాచారవృత్తేషు మత్తో న చాన్యః గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 క్షమామండలే భూపభూపాలవృందై సదా సేవితం యస్య పాదారవిందం గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 యశో మే గతం దిక్షు దాన ప్రతాప జగద్వస్తు సర్వం కరేయత్ ప్రసాదాత్ గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 న భోగేన యోగేన వాజిరాజౌ న కాంతాముఖేనైవ విత్తేషు చిత్తం గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 అరణ్యేన వా స్వస్య గేహేన కార్యే న దేహే మనోవర్తతే మే త్వనర్గే గురోరంగ్రిపద్మే మనశ్చేన లగ్నం తతకిం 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 రహస్యయుక్త శ్రీకార గూఢార్థ మహావిభూత్య ఓంకారమర్మ ప్రతిపాదినేభ్యాం నమో నమః శ్రీ గురు ఐంకార హ్రీంకార రహస్యయుక్త శ్రీంకార గూఢార్థ మహావిభూత్య ఓంకారమర్మ
प्रतिपादिनेभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् शिवशक्त्या युक्तो यदि भवति शक्तप्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीयां सम्भांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं सौरिकतमपि सहस्रेण शिरसा हरसंक्षुध्यैनं भजति बसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलदौ निमग्नानां दंश्रा मुररिपुवराहस्य भवति त्वदन्यपाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तप्रभवति मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिकाः वसन्तः सामन्तो मलयमरुदायो धनरदः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते वनत्काञ्चीदामा करिकलपकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरभिटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारे चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति
पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणीं चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलास्रत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्या दमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात् रुच्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुतासेद्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शिशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरीणा पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति ताम्रं जह्नवी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सह जननि संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीशरणिभिः दिवं सर्वामुर्वी मरुणिमनिमग्नां स्मरति यः भवन्त्यस्यत्रस्य ध्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कतिकतिन गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददो हरार्धं ध्यायेद्यो हरमहिषिते मन्मदकलां ससज्य संक्षोभं नयति वनितायित्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसं रुदित्वा मादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं
तपनसि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमानन्दलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्यः क्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता हेते सस्वन्मुकुलित करोतं समकुटाः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमण मसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखमुखाद्यादिविशदः कराळं यक्ष्वेलं कवलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरःकैटभविदः कठोरे कोटीरे स्खलसि जहि जम्बारिमकुटं प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवत्ताग्निर्विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिः कामक्षितिरदरविशीतकिरणः
स्मरोऽहं सस्यक्रस्तदनु च परामारहरयः अमीरुल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनगम् अतः शेषशेषी जयमुभयसाधारणतया स्थितः सम्बन्धो वां సమరసపరానందపరయో. కొంచెం వెనక్కి పెట్టండి అమ్మ, ఫ్యాన్ పెడుతుంది. ఫ్యాన్ కొంచెం ఫ్యాన్ ఫ్యాన్ ఇటు తిప్పండి అమ్మా, ఉక్కు పెడుతుంది బాగా. చక్రస్తం తపన శశికోటిద్యుతిధరం పరం శంభుం వందే పరిమిళిత పార్శ్వం వరజితా యమారాధ్యం భక్త్యా రవి శశి శుచీనామ విషయే నిరాలోకే లోకే నివసతి బాలో భువనే విశుద్ధౌతే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమాన వ్యవసితాం యయో కాంచాయాంచాః శశికిరణ సారూప్య శరణే విభూతాంతద్వాంత విలసతి చకోరీవ జగతి समुन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादश गुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिल मद्भ्यः पयैव तव स्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति तटित्वं तं शक्त्या तिमिरपरिपन्ति स्फुरणया स्फुरन्नानारत्नाभरण परिणदेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तम् अरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनकजननी मज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूरणशबलं चन्द्रशकलं धनुःसौनासीरं किमिति न निबध्नाति दिशणां दुनोतु ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे
यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्तस्मिन् मन्ये वलमदनवाटी विटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतस्सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्या दलिकलभसश्रीविरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुल्यः ललाटं लावण्यज्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिदः सुधालेपस्यूति परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्या दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तत्तन्नामव्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ संसर्गादलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा तदितरजने कुश्चन परा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुड इव पक्ष्माणि ददति पुराम्बेतुश्चित्तपर्तुं न पशुपति पराधीन हृदये दयामित्रैर्नेत्रैररुण धवलश्यामरुचिभिः नदस्सोणो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानामुपनयसि संवेदमनगं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापन्ने कर्णे जपनयन पैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषाः सपरिकाः
इयं च श्रीमद्दच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृसाद्रागीयस्य दरदलितलीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हन्ये वा हिमकरनिपातो हिमकरः अराळं ते पाळीयुगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरदम् यमारुह्य द्रुह्यत्यवनिरदमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्तिरमृतलहरी कौशलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलित शिरसः कुण्डलगणो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते सीतांसोरमृतलहरीराम्लरुचयः पिबन्ति स्वच्छन्दं लिसि लिसि भृशं काञ्चिकदिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पश्चाया तव जननी जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांस त्रिपुरहर निर्माल्य विमुखैः निशाकेन्द्रोपेन्द्रैः शशिविसिदकर्पूरशकलाः विलीयन्ते मातस्तव वदनताम्बूलकबलाः विविधमपदानं पशुपतेः त्वया रब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी लिचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिणावश्चलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते
कदङ्कारं भ्रूमस्तव चुबुकमौपम्यरहितं भुजाश्लेषा नित्यं पुरदमयितु कण्टकवती तव ग्रीवा दत्ते मुखकमलनाळश्रियमियं स्वतस्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका गले रेकास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमस्तीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतस्रुणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनैः नकेभ्यः संत्रस्यन् प्रथममदनादन्तकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कदमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचनं समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नखेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते भक्षोजाव्रमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपति पताके मनसिनः पिबन्तौ तौ यस्मादविदितवधू सङ्गरसिकौ कुमारावध्यापि द्विरदवदनक्रौञ्चदळनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां चाभोगो बिम्बादररुचिभिरन्तस्य वलितां प्रतापव्यामिश्रां पुरदमहितुं कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयःपारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनि कमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृसे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमप्रविशदिवनाभिं गुहरिणीं चिरो गङ्गावर्तः स्तनमकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो
नमन्मूर्ते नारीतिलकसेनकैस्तृच्यत इव चिरन्ते मध्यशत्रुटिततटिनीतीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विज्यत्तटघटितकूर्पासविदुरौ कशन्तौ दोर्मूले कनककलशाभौ कलयत तवत्रातुं भङ्गा दलमिति वलग्नं तनुभुवा त्रिदानद्धं देवि त्रिवलिलवलीवल्लिभिरिव विस्तारं क्षितिधरपति पार्वति निजात् नितम्बादाचिद्यत्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारस्थगयति लघुत्वं नयति च उभाभ्यामोरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां प्रणति कठिनाभ्यां गिरिसुते विदिग्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणधरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविसिको भाडमकृता यदग्रे दृश्यन्ते दशसरफलाः पादयुगली नकाग्रच्छद्मानः सुरमकुटसाणैकनिशिताः श्रुतीनामूदानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पाद्यः पशुपतिजटाजूटतटिनी ययो लाक्षा लक्ष्मीररुणहरि चूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानप्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्रस्खलनमदवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणां हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदन्ते कीर्तिना प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदि दयमानेन मनसा नकेर्नाकस्त्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमलिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमलिसमासानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे
निमज्जन्मज्जीवकरणचरणै षट्चरणतां पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितत् चलादाचक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणः हरिरुद्रेश्वरभृतः शिवस्वच्छाया कपटघटितप्रच्छदपटः त्वदीयानाभासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव तुषां दोग्धिकुतुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे दृशं तन्वी मध्ये रुदुरुरसिजारोहविषये जगत्तातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिर्कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तःपुरमसि ततः स्वशरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तदा हेते नीताः शतमकमुखा सिद्धिमतुलां तव द्वारोपान्तः स्थितिभिरणिमाद्याभिरमराः कलत्रं वैदात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं विवेयं विद्यार्थी तव चरणनिर्लेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपासव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिर्यं प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिर्यम् इदे लिचस्मेरे निरवधि गुणे नीति निपुणे निदाधारज्ञाने
नियमपरचित्तैकनिलये नियत्या निर्मुक्ता निखिल निगमान्तस्तुतपदे निरातङ्के नित्ये निगमय मदीयां स्तुतिमिमां कृतशशिकलाभ्यां निजतप फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोकत्रिभुवन शिवाभ्यां हृदि पुनः भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियम् गळन्ति शम्भो त्वच्छरितसरितः किल्बिषरजो दळन्ति दीकुल्या सरणिषु पतन्ति विजयतां दिशन्ति संसारभ्रमणपरितापोपशमनं वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोद्धारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपते चिदालम्बं साम्भं शिवमति विडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं सत्कृतफलं हरे ब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्बोजभजनं श्रुते शास्त्रे वैद्ये शकुनकविता गानपणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञं प्रीतिर्भवति मयि कोऽहं पशुपते पशो मां सर्वज्ञप्रदितकृपया पालय विभो श्रीललिता शिवज्योति सर्वकामदा श्रीगिरिनिलया निरामया सर्वमङ्गला श्रीललिता शिवज्योति सर्वकामदा नवमुलपरिपालिंचे जननी अनयमुमु कनिकरमुख कापाडे जननी मनसे वशमयि स्मरणे जीवनमयि मायनिवरणीयवे परमेश्वरि मंगलदायकि श्रीललिता शिवज्योति सर्वकामदा श्रीगिरिनिलया निरामया सर्वमङ्गला श्रीललिता शिवज्योति सर्वकामदा అందరి కన్నా చక్కని తల్లికి సూర్యహారతి అందాలే చల్లని తల్లికి చంద్రహారతి హారతి సకల నిగమ వినుత చరణ శాశ్వత మంగళ హారతి శ్రీలలితా శివజ్యోతి సర్వకామదా శ్రీగిరినిలయా నిరామయ సర్వమంగళా శ్రీలలితా శివజ్యోతి సర్వకామదా